ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्रागिवीयप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। अस्मिन् नवमे पाठे तत्र सर्वादौ वयं सूत्रं पठितवन्तः प्रशंसायां रूपपु इति। तत्र प्रशंसायां गम्यमानायां रूपप इति प्रत्ययः भवति सुबन्तात् अपि च तिङन्तात्। तिङश्च इत्यस्य अनुवृत्तेः तिङन्तात् इत्यपि अर्थः तत्र लभ्यते। ततः तत्र प्रशस्तः पटुरूपः प्रशस्तं पचति पचति रूपम् इति रूपद्वयं तत्र साधितं। ततः ईषदासमाप्तौ कल्पद्देश्यदेशीयरः इति अग्रे अस्माभिः सूत्रं पठितम्। ईषदसमाप्तिविशिष्टे अर्थे विद्यमानात् सुबन्तात् स्वार्थे कल्पद्देश्यदेशीयर एते प्रत्ययाः स्युः इति तस्य अर्थः दृष्टः। ईषद ऊनो विद्वान् विद्वत्कल्पः यशस्कल्पं यजुष्कल्पं विद्वद्देशीयः विद्वत्कल्पं पचतिकल्पम् इत्यादीनि उदाहरणानि तत्र क्रमशः अस्माभिः दृष्टानि। व्याख्यायां भाष्यादिग्रन्थगताः केचन सिद्धान्ताः अपि अस्माभिः दृष्टाः। यथा स्वार्थिकाः प्रकृतो लिङ्गवचनानि अनुवर्तन्ते, क्वचित् स्वार्थिकाः प्रकृतो लिङ्गवचनानि अनुवर्तन्ते इति। ततः विभाषासुपो बहुच् पुरस्तात्तु इति सूत्रं पठितम्। अस्य सूत्रस्य अर्थः दृष्टः। ईषदासमाप्तिविशिष्टे अर्थे सुबन्तात् बहुच् वा स्यात् स च प्रागेव न तु परतः इति तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। समीचीनं। ततः तत्र ईषदूनः पटुः बहुपटुः इति उदाहरणम् अस्माभिः साधितम्। अत्र पटुः इति सुबन्तात् बहुच् प्रत्ययः परतः न परन्तु पूर्वम् आगत्य स्थितः इति विशेषः अत्र अस्माभिः दृष्टः। ततः तत्र केचन सिद्धान्ताः व्याख्यायां पठिताः। नाम मुख्यतया इदं चर्चितं कृतद्धितसमासाश्च इत्यनेन प्रकृते सुब्लुक् न स्यात्, क्षन्तव्यः, समासान्तत्वाभावात् प्रातिपदिकत्वं न स्यात्। प्रातिपदिकत्वाभावात् सुबोधातु प्रातिपदिकयोः इत्यनेन यस्मात् सुबन्तात् बहुच् प्रातिपदिकस्य पूर्वं विहितः तत्र विहितस्य सुपः नाम यस्मात् सुबन्तात् तत्र विद्यमानः यः सुप् तस्य सुपः लोपः न स्यात्। न लोपः सुबोधातु प्रातिपदिकयोः इत्यनेन इति तत्र उक्तं। न तथा न प्रकृते अर्थवदधातुरप्रत्ययः प्रातिपदिकमित्यनेन अर्थवत्वात् प्रातिपदिकसंज्ञा वक्तुमेव शक्यते खलु इति प्रतिपादितं। तस्मात् समासग्रहणं व्यर्थम् इति न मन्तव्यं। यतः समासग्रहणस्य तत्र पृथक् प्रयोजनम् अस्माभिः दृष्टं वर्तते। अतः समासग्रहणम् अत्र व्यर्थं न सम्भवति। नाम प्रातिपदिकसंज्ञायाः अन्यः उपायः अत्र अस्त्येव। पुनः
समुदायात् समुदायात् सुबुत्पत्तौ नाम बहुच किञ्च पटु अनयोः प्रकृत्योः समुदायात् सुबुत्पत्तौ पुनः बहुपटुः इति रूपं तु सिद्धं तत्र भवत्येव। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् अस्माभिः पठिता। न चैवं सति प्रकृते बहुपटुरिति समुदायस्य पूर्वोत्पन्नसुविशिष्टस्य कथं प्रातिपदिकत्वम् असमासत्वादिति वाच्यम्। यत्र सङ्घाते पूर्वभागः पदं तत्र चेत् प्रातिपदिकसंज्ञा तर्हि समासस्य एव इति नियमशरीराभ्युपगमात् इति प्रागुक्तं प्राग् न विस्मर्तव्यं। न सर्वस्यापि स्वस्वस्थाने चारितार्थ्यं वर्तते। कृत्तद्धितसूत्रे समासग्रहणस्यापि नितान्तं चारितार्थ्यम् अथवा प्रयोजनं वर्तत एव इति एतावान् विषयः अस्माभिः तत्र गते पाठे पठितः। अधुना तत्र तद्धितेषु प्रागीवीयप्रकरणस्यास्य अस्माकं क्रमे दशमः पाठः आरब्धो भवति। तत्र विभाषा सुपो बहुच पुरस्तात् इत्यस्मिन्नेव सूत्रे विचारः ये अवशिष्टाः सन्ति प्रत्युदाहरणम् अथवा उदाहरणान्तरं तद्विषये चर्चा क्रियमाणा वर्तते। अग्रे कथ्यते न च समर्थानामिति सूत्रे वाग्रहणादेव सिद्धे विभाषाग्रहणं व्यर्थम् इति वाच्यम्। एवं खलु समर्थानां प्रथमाद्वा इति महाविभाषा या वर्तते तस्मात् वा इति सिद्धं भवति खलु। अतः प्रकृते विभाषा सुपो बहुच पुरस्तात् इत्यत्र विभाषा इति कथनस्य अपेक्षा का। एवं खलु तद् व्यर्थं नाम प्रकृते विभाषाग्रहणं व्यर्थम् इति न वक्तव्यं। कुतः कथयति बहुजभावपक्षे नाम यस्मिन् पक्षे बहुच न भवति पूर्वसूत्रविहितकल्पबाध्यर्थत्वात् नाम यस्मिन् पक्षे बहुच न भवति तस्मिन् पक्षे पूर्वसूत्रेण ये कल्पवादयः उक्ताः कल्पदेशे देशीयरः तेपि भवन्तु पक्षे तेपि भवन्तु एतदर्थम् अत्र विभाषा इति ग्रहणं कृतं वर्तते। एवं खलु अन्यथा किं स्यात् कथयति महाविभाषया अपवादेन मुक्ते उत्सर्गस्य न प्रवृत्तिः। एवं खलु अपवादेन मुक्ते सति पुनः पुनरुत्सर्गो न प्रवर्तते इति पूर्वमस्माभिः सिद्धान्तितं वर्तते खलु। अपवादेन मुक्तः यदि उत्सर्गः कः ईषदसमाप्तौ कल्पदेशे देशीयरः पुनः तस्य प्रवृत्तिः न भवति। एवं खलु अपवादे प्रवृत्ते उत्सर्गः न प्रवर्तते इति कथयति। इति सिद्धान्तात् बहुजभावे नाम बहुच प्रत्ययस्य अभावे वाक्यमेव स्यात्। एवं खलु अतः पक्षे कल्पवादयः एते स्युः इति एतदर्थमत्र विभाषा इत्यस्य पदस्य ग्रहणं कृतं वर्तते इति भावः। समीचीनं। ततः कथयति न च कल्पवादिनां बहुचा समानविषयकत्वात् निरवकाशत्वं शङ्क्यं। नाम कल्पवादयः ये वर्तन्ते तेषां स एव विषयः वर्तते यः विषयः बहुचः वर्तते। एवं खलु ईषदसमाप्तिः इत्याख्यः खलु विषयः तत्र उच्यते। कथयति समानविषयकत्वात् निरवकाशत्वं शङ्क्यं नाम तेषां निरवकाशत्वमेव न स्यात् इति न शङ्क्यम्। एवं खलु नाम अत्र भावः एषः
बहुच ईषदसमाप्तौ इत्यस्मिन् अर्थे विधीयते तर्हि सर्वेषु अपि अर्थेषु बहुचेव खलु भविष्यति किमर्थं कल्पबाधयः अपेक्षिताः इति कृत्वा तेषां निरवकाशत्वं स्यात् खलु अतः निरवकाशत्वात् तेषामपि प्रवृत्तिः भविष्यत्येव खलु अतः विभाषाग्रहणं व्यर्थं खलु इति तत्रैव आक्षेपः अस्ति परन्तु तथापि न चिन्तनीयं कुतः कथ्यते तेषां तिङन्ते सावकाशत्वात् नाम कुतः न चिन्तनीयं तेषां तिङन्ते सावकाशत्वं विभाषासु बहुचूरस्तात् इत्यनेन इति तिङन्तात् प्रत्ययोत्पत्तिं कर्तुं न शक्नोति बहुच तिङन्तात् पूर्वं न भवति सुपः परतः एव भवति कल्पबाधयस्तु तिङन्तादपि भवन्ति इति कृत्वा तेषां तत्र सावकाशत्वं भवति परन्तु पूर्वं पचति कल्पम् इत्येव एकमेव उदाहरणम् अस्माभिः तिङन्तपक्षे दृष्टं खलु तत्र अन्यानि अपि उदाहरणानि द्रष्टव्यानि देशीयपक्षे पचति देश्यम् एवं खलु देशीयपक्षे पचति देशीयः इति इमानि उदाहरणानि अन्यानि भवेयुः प्रायः तत्र सामान्यत्वात् अध्येतारः स्वयं ज्ञास्यन्ति इति कृत्वा नोक्तवान् स्यात् ग्रन्थकारः इति मम भाति तथापि एकवारं कदाचित् काशिकाकारः व्याख्यातवान् स्यात् वा इति द्रष्टव्यं न सः अपि तत्र पचति कल्पम् इत्येव कथितवान् पचति देश्यः पचति देशीयरः पचति देशीयः इति तु न कथयन्नस्ति अस्तु पश्यामः कश्चन प्रतिषेधः निषेधः वा अथवा कश्चन सिद्धान्तः अग्रे आगच्छेत् चिन्तयिष्यामः सद्यः अग्रे गच्छामः अस्तु तर्हि किमुक्तं तेषां तिङन्ते नाम कल्पवादिनां तिङन्ते सावकाशत्वं वर्तते अतः विभाषाग्रहणं प्रकृते कर्तव्यमेव एवं खलु अग्रे कथयति एतद् अभिप्रेत्य आह पटुकल्प इति नाम पक्षे कल्पबाधयः अपि भवन्ति अतः तत्र ईशन्यूनः पटुः इत्यस्मिन् अर्थे कल्पपि सति पक्षे पटुकल्पः इत्यादीनि रूपाणि पटुकल्पः देशीयः पटुदेश्यः इत्यादीनि अपि रूपाणि तत्र भवन्ति समीचीनम् अग्रे कथयति ननु सुबन्तात् तद्धितोत्पत्तिः इति सिद्धान्तात् एवं खलु घकालतनेषु कालनाम्नः इत्यादि सिद्धान्तं पुरस्कृत्य अस्माभिः प्रतिपादितं यत् सुबन्तादेव तद्धितोत्पत्तिर्भवति इति सिद्धान्तात् इह सुबग्रहणं व्यर्थम् इति पृच्छति नाम अत्र सुबग्रहणमेव न कार्यम् इति पृच्छति वा न वा एवं किल कथयति अतः पृच्छति सुपः किमिति मूले पृच्छति सुपः किं यजति कल्पम् कथयति तिङश्च इत्यनुवृत्तिनिवृत्त्यर्थं सुग्रहणं नाम तिङश्च एतस्मात् तिङः इति पदस्य अनुवर्तनं न स्याद्यथा एवं खलु तदर्थं सुग्रहणम् अग्रे कथयति न च अस्वरितत्वादेव तदनुवृत्तिर्न भविष्यति वाच्यं नाम गतसूत्रे नाम तिङश्च इत्यत्र तिङश्च इति अस्वरितः विधीयतां स्वरः स्वरितत्वकरणं तस्य मास्तु अतः अनुवर्तनम् अत्र न भविष्यति अतः प्रकृते सुपः इति ग्रहणं नापेक्षितं खलु इति पूर्वपक्षी वदति तस्य कृते अपि उच्यते तथा न वाच्यं कुतः कथयति अव्ययसर्वनाम्नाम् इत्याद्युत्तरसूत्रे नाम अव्ययसर्वनाम अगच् प्राक्टेः अग्रे सूत्रं पठिष्यते अचिरेण इत्याद्युत्तरसूत्रे तिङश्च इति अनुवृत्तेः आवश्यकतया तस्य स्वरितत्व आवश्यकत्वादिति भाष्यस्पष्टम् नाम अव्ययसर्वनाम्नाम् अगच् प्राक्टेः इत्यत्र तस्य अनुवर्तनम् अपेक्षितं तिङश्च इत्यस्य अनुवर्तनं तत्र अपेक्षितं तच्च तदैव सम्भविष्यति यदा स्वरितत्वकरणं तत्र भविष्यति
स्वरितत्वं तत्र तिङश्च इत्यत्र भविष्यति। आम्, मध्ये तस्य स्पर्शः न भवति, यतः अत्र सुपः इति पदग्रहणं कृतं वर्तते। अयं विषयः भाष्ये उक्तः वर्तते। सम्यक्। अग्रे कथयति, एतदभिप्रेत्याह नाम एतमभिप्रायं पुरस्कृत्य कथयति, यजति कल्पम् नाम यजति इति क्रियापदं वर्तते, तस्मात् चेत् कल्पबाधयः अथवा कल्पमेव तत्र अयं बहुच न भवति, अन्यथा बहुयजति इति अनिष्टं रूपं भवति स्म ईषद्न्यूनार्थे, अतः सुग्रहणम् अपेक्षितम् इत्युच्यते। समीचीनम्। अग्रे कथयति, तुग्रहणं तु नाम विभाषा सुपो बहुच पुरस्तात् तु इति खलु उक्तं, तर्हि तत्र तुग्रहणं कुतः कृतं वर्तते तदुच्यते। तुग्रहणं तु स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यनुवर्तन्ते, क्वचित् अतिवर्तन्ते। पूर्वं क्वचित् इति आसीत् खलु, क्वचित् स्वार्थिकाः प्रकृतितः लिङ्गवचनानि अनुवर्तन्ते, तत्र अतिवर्तन्ते इति स्यात् वा इति, यतः अत्र अतिवर्तन्ते इति उच्यमानं वर्तते। एवं खलु, अतः पूर्वमस्माभिः पठितं तत्र स्मरणाय अतिवर्तन्ते इति वक्तव्यम्। अतिवर्तन्ते इति अग्रे वक्ष्यते इति फुट्नोट् मध्ये मया लिखितं मम सौकर्यार्थं, भवन्तः अपि नाम अवगमनाय इति। अस्तु, आं तर्हि किं कथयति, नाम तुग्रहणं तु स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यनुवर्तन्ते, एवं किल। नाम प्रकृतेः यथा लिङ्गं यथा वचनं तद्वत् स्वार्थिकान्तस्यापि लिङ्गम् अथवा वचनं भवति इति उच्यते। क्वचित् अतिवर्तन्ते, क्वचित् तथा न भवति, क्वचित् विशेष्यानुसारं लिङ्गम् अथवा वचनं भवति, यथा अस्माभिः तत्र गुडकल्पाद्राक्षा इत्यत्र दृष्टं। समीचीनं। ततः कथयति अग्रे, इति ज्ञापनार्थं, नाम तुग्रहणम् एतद् ज्ञापनार्थं वर्तते इति भाष्ये स्पष्टं, भाष्ये इदम् उक्तं वर्तते इति भावः। समीचीनं। ततः अस्मिन् सूत्रे तावत् एतावानेव विशेषः भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रे च सूत्रं वर्तते एवं, तत्र उच्यते प्रकारवचने यथा क्षन्तव्यः, प्रकारवचने जातीयर् इति अस्ति सूत्रं। प्रकारवचने थाल् इत्यपि अस्ति, तदस्माभिः पूर्वं पठितम्। सम्यक्। तत्र प्रकारवचने सप्तम्यन्तमिदं पदं भवति, जातीयर् इति च प्रथमान्तं भवति। सम्यक्। तत्र प्रकारस्य वचनं प्रकारवचनं तस्मिन् प्रकारवचने इति तत्र षष्ठीतत्पुरुषसमासः अवगन्तव्यः। जातीयर् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। प्रकृतसूत्रं प्रति तत्र विभाषा सुपो बहुचपुरस्तात् इत्यस्मात् सूत्रात् सुपः इत्यनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। व्याख्याता कथयति, प्रकारवचने थाल् इत्यतः वैलक्षण्यम् आह, नाम प्रकारवचने थाल् इत्यत्र यः अर्थः, यः प्रत्ययः यस्मिन् अर्थे गृहीतः, तत्र उक्ते अर्थे प्रकृते च उक्ते अर्थे किञ्चन वैलक्षण्यमस्ति वा न वा इति प्रतिपादयति। किं कथयति, प्रकारवति चायमिति मूले उक्तं। प्रकारवति चायं, प्रकारवत्येव इत्यर्थः, नाम प्रकारवति अर्थे एव इति अयं भवति जातीयर् इति। अग्रे उक्तं थाल् तु प्रकारमात्रे,
थाल् प्रत्ययः प्रकारमात्रे विहितः, अयं तु प्रकारवत्यर्थे विधीयते। प्रकारः अस्य अस्ति इति, प्रकारवान् तस्मिन् अर्थे अयं प्रत्ययः विधीयते इति भावः। व्याख्याता कथयति तत्र, वस्तुतस्तु प्रकारवतीति, वस्तुतस्तु उभयमपि प्रकारवती इति न्याय्यम्। नाम तत्रापि अत्रापि, तत्रापि नाम प्रकारवचने थाल्, तत्रापि प्रकारवती एव प्रत्ययः अवगन्तव्यः। कुतः? अविशेषात् इत्युच्यते। नाम विशेषः अत्र कोऽपि नास्ति इति व्याख्यात्रा यदुच्यमानं वर्तते तद् द्रष्टव्यम्, उदग्रन्थे क्व अस्ति इति, अथवा व्याख्यातुः अभिमतं वा इति कथयति। अन्यथा तथा इत्यत्र सः प्रकारः इत्येव अर्थः स्यात्। सः प्रकारः इति स्यात्, परन्तु तेन प्रकारेण इति खलु तत्र वयम् अर्थम् अवगच्छामः। अतः प्रकारवती, उभयमपि प्रकारवती इत्येव न्याय्यम् इति उच्यमानं वर्तते अत्र। समीचीनम्। अग्रे कथयति, न च किमादिभ्यः विशिष्य विहितेन थाला, किं सर्वनाम बहुभ्यो द्व्यादिभ्यः इत्यनेन खलु थाल विधीयते। जातीयरो बाधात्, जातीयर् इत्यस्य सूत्रस्य इति प्रत्ययस्य यः प्रत्ययः अत्र उच्यमानः वर्तते, जातीयरो बाधात् तज्जातीयः इत्यादि असिद्धिरिति वाच्यं। नाम तज्जातीयः इत्यादयः प्रयोगाः न स्युः इति न वक्तव्यं। कुतः? जात्यन्ताच्छबन्धुनि इति तज्जात्यादिशब्दात् छप्रत्ययेन एव तज्जातीयादिसिद्धेः, नाम तज्जातीय इति प्रयोगः एव खलु अपेक्षितः भवतः कृते। तस्मिन्नेव च अर्थे खलु अपेक्षितः। सः प्रयोगः तु प्रकारान्तरेणापि सिद्ध्यति, जात्यन्ताच्छबन्धुनि इत्यनेनापि सिद्ध्यति। अतः प्रकृते उभयमपि प्रकारवती इति वक्तुं नास्ति क्लेशः इति कथयन्नस्ति एषः। कथयति अग्रे, अतएव यथाजातीयकः इत्यादि भाष्यप्रयोगाः सङ्गच्छन्ते। अतएव भाष्ये अपि प्रयोगः दृश्यते खलु, अन्यथा सः प्रयोगः एव कथं सिद्धः भवेत् वा न वा इति कश्चन मूले अनुक्तोऽपि विचारः अस्मत्स्पष्टतार्थम् अत्र उक्तः। अत्र इतोपि चिन्तनं कर्तुं शक्यते, इतोपि अधिकस्पष्टतायै। सम्यक्। अग्रे इतोपि कथयन् अस्ति, जात्या नैव जयादित्यस्तु, अर्थात् काशिकायाः रचयिता जयादित्यस्तु अत्र प्रकारः भेदः, नाम अत्र प्रकारः नाम भेदः इति कथयति। थाल् विधौ सामान्यस्य भेदकः विशेषः प्रकारः इति आह। अत्र नाम प्रकारवचने जातीयर् इत्यत्र प्रकारः अर्थात् भेदः, प्रकारवचने थाल् इत्यत्र सामान्यस्य भेदकः विशेषः प्रकारः भवति इति भेदम् इति व्यत्यासं कथयति इति भावः। अग्रे कथयति, वामनस्तु सादृश्यं भेदः, सादृश्यं भेदश्च इति उभयमपि प्रकार इत्याह। नाम उभयत्रापि तत्र नैव सादृश्यं भेदश्च प्रकारशब्द उभयत्रापि सः सादृश्यं भेदः इति उभयमपि कथयति। कः? वामनः, वामनाचार्यः इत्यर्थः। अग्रे उच्यते, तर्हि उदाहरणं किम् अस्ति? पटुप्रकारः, पटुजातीयः कथयति, प्रकारवति चायं थाले तु प्रकारमात्रे, एवं खलु। वस्तुतः उदाहरणं पटुप्रकारः इति न साधनीयः, उदाहरणं तु पटुजातीयः इति साधनीयः। एवं किल, नाम पटुसदृशः पटुतुल्यः इति वा अर्थः तत्र आहत्य ग्राह्यः भवति। पटुप्रकारः नाम अस्मिन् अर्थे जातीयर् इति प्रत्ययः, पटुजातीयः इति प्रयोगः सिद्धः भवति इति भावः। एवं खलु। किञ्च प्रकारवचने थाल् इत्यनेन पटुशब्दात् थाल् भवितुमर्हति वा? न खलु। कुतः? यतः किं
किं सर्वनाम्नो बहुभ्यो द्वयादिभ्यः किं सर्वनाम बहुभ्यो द्वयादिभ्यः इत्येतेभ्यः एव सः थाल् विहितः। अतः थाल् अत्र न भवितुमर्हति, नाम तेन अत्र थाल् भवितुं नार्हति पटु इत्यादिभ्यः शब्देभ्यः इति भावः। इति अयं कश्चन विशेषः प्रकारवचने जातीयर् इति सूत्रे भवति। अधुना तावत् अग्रिमं सूत्रं वयमत्र पश्यामः। अग्रिमं च सूत्रं भवति प्रागिवात् कः इति। तत्र वस्तुतः अत्र आगत्य ज्ञाप्यमानं वर्तते यद् इवाधिकारः इतः आरभ्य इवे प्रतिकृतौ इति अग्रे एकं सूत्रम् आयास्यति तावत् पर्यन्तः वर्तते इति भावः। तत्र सूत्रे प्राक् इति प्रथमं पदं भवति, अव्ययपदं तत्। इवात् इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। कः कः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तम् इदं पदं भवति। एवं किल। कः इति क शब्दस्य एव प्रथमान्तः भवति। तत्र किं शब्दस्य प्रथमाविभक्तेः एकवचनान्तः कः इति भवति इति नास्ति। समीचीनं। ततः प्रकृते विभाषा सुपो बहुचपुरस्तात्तु इत्यस्मात् सूत्रात् सुपः इत्यनुवर्तते। ततः तद्धिताः ज्ञाप्रातिपदिकाः प्रत्ययः परश्च इत्येते च अधिकाराः अत्र लभ्यन्ते। समीचीनं। प्रकृते कथयति तदेव सूत्रमूले पश्यामः। ततो पूर्वं व्याख्याता कथयन्नस्ति किञ्चित्, तत् पश्यामः। इव शब्दः तद्घटितसूत्रपरः इति मत्वा आह। नाम इव शब्दः घटितः भवति यस्मिन् सूत्रे, तत्सूत्रपरः अयम् इव शब्दः भवति इति मत्वा आह। इवे प्रतीति मूले पश्यन्तु, इवे प्रतिकृतौ इत्यतः प्राक्काधिकारः। इवे प्रतिकृतौ इत्यस्मात् सूत्रात् पूर्वं क इत्यस्य अधिकारो भवति इत्यर्थः। एवं खलु। पञ्चमाध्यायस्य तृतीयपादस्य नाम अस्य एव पादस्य षण्णवतितमं सूत्रम् इदं भवति। किम्? इवे प्रतिकृतौ इत्यतः पूर्वं तर्हि वयं कतिथं सूत्रं पठन्तः स्मः? सप्ततितमं सूत्रं पठन्तः स्मः। इतोपि 25 सूत्राणि भवन्ति यत्र काधिकारः वर्तते इति। समीचीनं। ततः काधिकारं संसूच्य अग्रिमं सूत्रं तत्र पठ्यते। सूत्रं वर्तते एवम्। अव्ययसर्वनाम्नामकच् प्राक्तेः इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। अव्ययसर्वनाम्नाम् इति षष्ठ्यन्तं पदं भवति। अकच् इति प्रथमान्तं भवति। प्राक् इति प्रथमान्तं क्षन्तव्यः, अव्ययपदं भवति। टेः इति तत्र पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। प्राक् शब्दयोगे पञ्चमी अन्यारादितरर्थादिच्छब्दान् सूत्रपदायाः युक्ते इत्यनेन। एवं खलु। ततः प्रकृते अग्रे कथयति। अत्र किं किम् अनुवर्तते इत्यपि खलु द्रष्टव्यं। प्रकृते प्रागिवात् कः इति तु अस्ति, तस्मात् प्रागिवात् इति अनुवर्तते। तिङश्च इति समग्रं सूत्रं लभ्यते। प्रत्ययः परश्च तद्धिताः
अत्र परश्च इत्यस्यापि सम्बन्धः नास्ति, यतोहि टेः पूर्वमेव अयं प्रत्ययः भवति। सम्यक्। ततः कथं टेः पूर्वम् अकच् भवति इति तु उदाहरणे अस्माभिः द्रष्टव्यं वर्तते। किञ्च नायं नूतनः विषयः अस्माकं कृते शब्दाधिकारादारभ्य एतावत् पर्यन्तं मध्ये मध्ये वयम् अस्य अकचः विषये तत्र तत्र चर्चां कुर्वन्तः एव स्मः। परन्तु प्रकरणानुरोधेन अधुना अत्र आगत्य इदं सूत्रं पठ्यमानं वर्तते। समीचीनं। ततः अनुवर्तते इति मूले पश्यन्तु तिङश्च इत्यनुवर्तते। कथयति मण्डूकप्लुत्या इति शेषः। मण्डूकप्लुतगतिन्यायेन दूरादपि आगत्य अत्र तिङश्च इति कूर्दित्वा तिष्ठति इति भावः। तदनन्तरं सूत्रस्य अर्थम् अस्ति कथयन् अव्ययसर्वनाम्नां तिङन्तां च टेः प्राक् अकच् स्यात् इत्यर्थः। एवं खलु अव्ययानि यानि सन्ति तेषां सर्वनामशब्दाश्च ये वर्तन्ते तेषां तिङन्तानि यानि च पदानि वर्तन्ते तेषां टेः पूर्वम् अकच् इति प्रत्ययः भवति। सम्यक् वा न वा? कथयति अकचि ककारात् अकारः उच्चारणार्थः। ककारात् परतः यः अकारः तत्र वर्तते सः उच्चारणार्थः वर्तते। चकारः इत् तर्हि आहत्य किम् अवशिष्यते अन्ते क। अतः कथयति ककारान्तः प्रत्ययः, नाम अयं प्रत्ययः ककारान्तः एव भवति इति। अग्रे उच्यते अयमपि प्रागिवादधिकारः इति। नाम यथा प्रागिवात् कः इति इवे प्रतिकृतौ इत्यस्मात् पूर्वं कस्य अधिकारः भवति, अर्थात् कप् प्रत्ययस्य अधिकारः भवति। तद्वत् प्रकृते अपि अयम् अधिकारः अपि ततः पूर्वम् अत्र अनुवर्तते। अर्थात् इतः परम् अव्ययेभ्यः यदि प्रत्ययः विधेयः, सर्वनामशब्देभ्यः यदि प्रत्ययः विधेयः, तिङन्तेभ्यश्च यदि प्रत्ययः विधेयः, तर्हि अकच् प्रत्ययः तेभ्यः विधेयः। ये तु एतत् सूत्रपरिगणने नान्तर्भवन्ति, यदव्ययं नास्ति, यत् सर्वनाम संज्ञकं नास्ति, यच्च तिङन्तं नास्ति, तस्मात् तु कप्रत्यय एव भविष्यति इति भावः। सम्यक् इति यद्यपि अस्य उदाहरणानि अस्माभिः अनुपदमेव अग्रे पठिष्यन्ते। अयम् अधिकारः उक्तः, नाम अकच् अस्यां स्थितौ भवति, कस्मिन् अर्थे भवति इति तु वक्तव्यम् अस्ति अग्रे। कस्मिन् अर्थे नाम अर्थाः अपि तत्र विशिष्टाः कथयिष्यन्ते। स्वार्थः एव, परन्तु स्वार्थे सति तत्र स्वस्य अर्थः कीदृशः ग्राह्यः इत्यपि अग्रे अस्माभिः अत्र द्रष्टव्यं वर्तते। सम्यक् कथयति सूत्रमस्ति अग्रे कस्य चदः इत्यस्ति। तत्र प्रकृते प्रथमं पदं भवति कस्य, षष्ठ्यन्तम् इदं पदं भवति। च इति द्वितीयं पदं भवति, अव्ययपदं भवति। दः इति प्रथमान्तं पदं भवति। समीचीनं। कस्य इति कशब्दस्य अकारान्तस्य षष्ठ्यन्तं भवति। किं शब्दस्य षष्ठ्यन्तं तु इदं नास्ति, कस्य इति। समीचीनम्। अग्रे कथयति
व्याख्याता कथयति नाम अस्तु अत्र किं किम् अनुवर्तते इत्यपि द्रष्टव्यम्। तदेव कथयति पूर्वसूत्रे अव्ययसर्वनाम्नाम् इति समासनिर्देशे अपि एकदेशे स्वरितत्वप्रतिज्ञाबलात् अव्ययग्रहणम् एव अत्र अनुवर्तते। एवं गतसूत्रात् स्वरितत्वप्रतिज्ञाबलात् न स्वरितत्वं यत्र कृतं वर्तते अथवा स्वरितत्वम् अत्रैव अस्ति इति प्रतिज्ञा अत्र भवति नाम एवम् अत्र अभ्युपगम्यते। अतः यतः प्रतिज्ञायते अभ्युपगम्यते इति खलु प्रतिज्ञा। प्रतिज्ञानुनासिक्याः पाणिनीयाः यथा स्मः तद्वत् एषा अपि प्रतिज्ञाबलादेव व्यवस्था ज्ञाता भवति किं कस्य स्वरितत्वं कस्य न इति। समीचीनम् उच्यते पूर्वसूत्रे अव्यय सर्वनाम्नाम् इति निर्देशे अपि एकदेशे स्वरितत्वपरिज्ञाबलात् अव्ययग्रहणम् एव अत्र अनुवर्तते अन्ये नानुवर्तन्ते इति भावः। कथयति कस्य इति ककारात् अकारः उच्चारणार्थः नाम व्यञ्जनभूतः ककार एव अत्र अपेक्षितः अकारसहितः क इति वर्णस्तु अत्र नापेक्षितः इति भावः। समीचीनम् ककारस्येति विवक्षितम् अस्तु तेन अव्ययस्य विशेषणात् तदन्तविधिः तदाह कान्ताव्ययस्य इति मूले पश्यामः सूत्रार्थं पश्यामः कान्ताव्ययस्य नाम तादृशम् अव्ययं यत् ककारान्तं भवति कान्तानि अव्ययानि नाम ककारान्तानि अव्ययानि यानि वर्तन्ते अथवा यद्वर्तते तस्य कान्तस्य अव्ययस्य दकारान्तादेशः स्यात् अकच्च नाम दकारान्तादेशः भविष्यति अकच् इत्यपि भविष्यति इति भावः। कथयति अकच्च चकारेण तदनुकर्षादिति भावः इति नाम कस्य चतः इत्यत्र चकारद्वारा तस्य अनुकर्षणं क्रियते इति भावः। समीचीनम् कथयति एतेन अकचसन्नियोगशिष्टः एव अयं दकारः इत्युक्तं भवति नाम अकचि सत्येव नाम अकच्च अस्ति चेदेव अयं दकारः भवति अन्यथा न भवति इति भावः अन्यथा तु ककारस्तथैव स्थास्यति इति भावः। कथयति अयमपि प्रागिवादधिकारः इवे प्रतिकृतौ इत्यतः पूर्वं एषः अधिकारः भवति इति अधिकारत्रयम् अस्माभिः अत्र पठितम्। एवं खलु अग्रे सूत्रम् अस्ति अज्ञाते सप्तम्यन्तं पदं भवति इदम् अज्ञाते न ज्ञातम् अज्ञातम् इति समासः अत्र भवति अज्ञाते सप्तमी विभक्तेः एकवचनान्तम् इदं रूपं भवति। एवं खलु प्रकृते तदेव प्रागिवात्कः इति अस्ति अकच् प्राक्टेः इत्यपि अनुवर्तते तिङश्च इत्यस्यापि अनुवर्तनं वर्तते। पश्यन्तु व्याख्याता किं कथयति तत् पश्यामः। कथयति अज्ञाते अर्थे विद्यमानात् सुबन्तात् स्वार्थे कप्रत्ययः स्यात् इति अव्ययसर्वनाम्नां तिङन्तानां च टेः प्राक् अकच् स्यात् इति। एवं खलु अज्ञातार्थे यः सुबन्तं यद् विद्यते अज्ञातार्थे तस्मात् कप्रत्ययः भवति परन्तु स्वार्थे नाम यत् सुबन्तम् अज्ञातार्थे वर्तते तस्य स्वकीयः अज्ञातः यः अर्थः वर्तते तस्मिन्नेव अर्थे कप्रत्ययः भवति कप्रत्ययस्य पृथक्तया अर्थः नास्ति इति अर्थः। समीचीनम् कथयति अव्ययसर्वनाम्नां तिङन्ताञ्च टेः प्राक् अकच् स्यात् नाम अज्ञाते इत्यस्य अर्थः इदानीम् अधिकारत्रयमपि पुरस्कृत्य अस्माभिः पूर्तिं प्रतिनेयः।
वा न वा? अधिकारत्रयमपि यदस्माभिः पठितं तदधिकारत्रयमपि पुरस्कृत्य अज्ञाते इत्यस्य सूत्रस्य अर्थः कर्तव्यः भविष्यति। अतः प्रथमः अधिकारः यः उक्तः तस्य प्रवृत्तिः जाता, नाम अज्ञातार्थे विद्यमानात् सुबन्तात् स्वार्थैकप्रत्ययः स्यात्। पुनः अव्ययसर्वनाम्नां तिङन्तानाञ्च टेः प्राक् अकच् स्यात्। कस्मिन् अर्थे? अज्ञातार्थे। स्वार्थः अत्र अज्ञातः वर्तते, तस्मिन्नेव अर्थे अकच् प्रत्ययः अपि कथयति। तत्रापि ककारान्त अव्ययानां दकारान्तादेशः स्यात् इत्यर्थः। नाम अकचि सति ककारान्तं यदि किमपि अव्ययं वर्तते तस्य स्थाने दकारान्तः आदेशः अपि भविष्यति इति कस्यचिदः इत्यनेन उक्तम्। अतः इतः अग्रे सूत्राणाम् अर्थः अस्माभिः एतदधिकारत्रयमादाय एतदधिकारत्रयं स्वीकृत्य कर्तव्यः। किमधिकारत्रयं? प्रागिवात्कः, अव्ययसर्वनाम्नामकच् प्राक्टेः, कस्यचिदः इति। समीचीनम्। ततः अग्रे उच्यते उदाहरणं। कस्यायम् अश्वः, अश्वकः। कस्यायम् अर्थात् स्यात् इत्यर्थः। नाम कस्यायम् अश्वः स्यात्। स्यात् इति कुतः? नाम न ज्ञायते खलु अश्वः कस्य। अतः अयम् अश्वकः वर्तते, अज्ञातः अश्वकः एवं खलु। तदेव कथयति अज्ञातत्वाभिनयोऽयं। नाम अज्ञातत्वस्य अभिनयः अयं वर्तते। अरे कस्य अयम् अश्वः, कस्य अयम् इति कृत्वा अयम् अश्वकः इति प्रयुज्यते। तत्र कस्य अयम् अश्वकः इति कथयति। अज्ञातः अश्वः इति विग्रहः अज्ञातः अश्वः इति भवति। समीचीनम्। अग्रे पुनः उदाहरणं ददाति। उच्चकैः इति। उच्चैरित्यव्ययस्य टेः प्रागकच् एवं खलु। उच्चकैस् इति भवति सकारान्तम् अव्ययमिदं। सस्य ऋत्वे सर्गे सति उच्चकैः इति रूपं लभ्यते, तत्तु अस्ति एव एवं खलु। अतः टेः प्राक् अत्र अकच् भवति। उच्चैस् इत्यत्र टिभागः कः? ऐस् इति। ततः पूर्वमागत्य अकच् स्थास्यति, यतः अव्ययम् इदम्। अतः अज्ञाते इत्यस्य प्रवृत्तौ सत्याम् अकच् सर्वनाम्ने अव्ययनाम्नाम् अकच् सर्वनाम्ना अव्ययसर्वनाम्नाम् अकच् प्राक्टेः इति अकच् तत्र भवति। समीचीनं। तर्हि उच् अक् ऐस् उच्चकैस् सुप्रत्ययः तस्य तत्र अव्ययादाप्सुपः इत्यनेन लोपः, सस्य ऋत्वविसर्गे सति उच्चकैः इति रूपं सिद्धं भवति। एवं किल। अत्रापि कियदुच्चैः इति न, अस्य उच्चैस्त्वम् अज्ञातम् इति भावः। अग्रे नीचकैः इत्यपि उदाहरणं दत्तं। तत्रापि नीचैस् इति अव्ययं भवति। तस्मात् तदेव टेः प्राक् अकच् प्रत्ययः भवति। अतः नीच अक् ऐस् नीचकैस् सस्य ऋत्वविसर्गे सति नीचकैः। नाम कियद् नीचैः वर्तते इति न ज्ञायते, अज्ञातं वर्तते अस्य नीचैस्त्वं। सम्यक्। तदेव कथयन् अस्ति अग्रे। उच्चैरित्यव्ययस्य टेः प्राक् अकच्। सर्वनाम्नः उदाहरणं ददाति। सर्वके, विश्वकः, विश्वके, सर्वके, विश्वक इति एवं खलु। बहुवचनस्य इदं रूपं दत्तम् अस्ति। सर्वके
अत्र सर्वनामकार्यमपि दर्शितं वर्तते, यद्यपि एकवचने अपि कथयितुं शक्यते सर्वकः, एवं खलु। तर्हि सर्वके इति रूपं तत्र प्रदत्तं वर्तते। सर्वनामशब्दः वर्तते, अतः टेः पूर्वमेव अकच् तिष्ठति। टिः कः? अ, अन्ते विद्यमानः अ। सर्व अक् सर्वका, जसि परतः जसषि इति वयं जानीमः, सर्वके इति रूपं सिद्धं भवति। एवं खलु। ततः तत्र विश्वके इत्यपि तथैव नास्ति विशेषः। विश्व इत्यत्र अकारात् पूर्वम् अकच् भवति, जसि परतः जसषि इति आदगुणः इत्यादिकं कृत्वा विश्वके इति रूपं सिद्धं भवति। अग्रे कथयति ननु, इदानीम् अग्रे एकं वार्तिकं पठ्यमानं वर्तते। तस्य वार्तिकस्य अस्माभिः जागरूकतया अर्थः अवगन्तव्यः वर्तते, परन्तु ततः पूर्वं तस्य वार्तिकस्य आवश्यकतां, तस्मिन् वार्तिके प्रवेष्टुं च यद्यदपेक्षितं तस्य च उद्बोधनम् अवतरणिकारूपेण अस्माकं कृते व्याख्याता अधुना कुर्वन् अस्ति। किं कथयति? ननु अव्ययसर्वनाम्नामकचप्राक्टेः इति सूत्रे सुपः इत्यनुवृत्तेः सुबन्तानां सर्वनाम्नां टेः प्राक् अकच् इति फलितम्। एवं खलु। टेः प्राक् अकच् भवति। सुबन्तानां सर्वनाम्नां टेः प्राक् अकच् इति फलितम्। कथयति तथा सति युवयोः आवयोः युष्मासु अस्मासु युष्माभिः अस्माभिः इत्यत्र सुबन्तानां टेः प्राग् अकचि, नाम सुबन्तानि यानि सन्ति तेषां टेः प्राग् अकच् यदि विधीयेत, तर्हि युवकयोः आवकयोः युष्मकासु अस्मकासु युष्मकाभिः अस्मकाभिः इति न स्युः। यदि अपेक्षितानि इमानि रूपाणि सन्ति, किं? युवकयोः आवकयोः। यदि सुबन्तानाम् अकच् स्यात् तर्हि किं स्यात्? तदेव कथयति। युवयकोः अवयकोः युष्मासकु अस्मासकु युष्माभकिः अस्माभकिः इति स्युः। इमानि तु अनिष्टानि सन्ति। एवं खलु। यतोहि तदेव नाम अव्ययसर्वनाम्ना इत्यस्मिन् सूत्रे सुपः इत्यस्य अनुवर्तनं भवति खलु। तिङश्च इत्येव अस्ति एव, सुपः इत्यस्यापि भवत्येव। अत एव सूत्रार्थः कः दृष्टः अस्माभिः? अव्ययसर्वनाम्नां तिङन्तानां च टेः प्राक् अकच् स्यात् इत्यर्थः। तत्र सुबन्तस्यापि अनुवर्तनम् अस्ति एव। यतः सुबन्तादेव तद्धितोत्पत्तिः भवति इति तु अस्ति एव, परन्तु प्रकृते विभाषासुपो बहुच पुरस्तात् इत्यस्मात् सुपः इत्यपि अनुवर्तते एव। यद्यपि मूलसूत्रार्थः न उक्तः, परन्तु समग्रं विवरणं दृष्ट्वा अयं सूत्रार्थः भवति इति अस्माभिः वक्तव्यम्। आदौ सुबन्तं निष्पन्नं किम्? इदमेव युवकयोः आवकयोः क्षन्तव्यः युवयोः आवयोः युष्मासु अस्मासु अस्माभिः युष्माभिः अस्माभिः इति सुबन्तानि निष्पन्नानि सन्ति। कुतः? यतोहि एतेषाम् अन्ते सुबन्तानि सन्ति। इमानि च कथं सम्पन्नानि इत्येतस्मिन् विषये अस्माभिः पूर्वं विस्तरेण पठितं च अस्ति शब्दाधिकारे। एवं खलु। तर्हि इमे प्रयोगाः न स्युः यदि सुबन्तात् अकच् स्यात् अथवा सुबन्तस्य अकच् स्यात् टेः प्राक्। तर्हि कानि स्युः? युवयोः इत्यपेक्षया युवयकोः इति अनिष्टं स्यात्। स्पष्टतार्थं पुनः पठन् अस्मि। आवयोः इत्यपेक्षया आवयकोः इति स्यात्। एवं खलु। पूर्वं तर्हि नाम आवकयोः इत्यपेक्षया आवयकोः इति स्यात्। पुनः वदामि। युवकयोः इत्यपेक्षया युवयकोः इति स्यात्। अपेक्षितं तु युवकयोः। आवकयोः इत्यपेक्षया आवयकोः इति स्यात्। अपेक्षितं तु आवकयोः इत्येव।
अपेक्षितस्य युष्मकासु इत्यपेक्षया युष्माकसु इति स्यात्। अपेक्षितस्य अस्मकासु इत्यपेक्षया अस्मासकु इति स्यात्। अपेक्षितस्य युष्माभिः इत्यस्यापेक्षया युष्माभकिः इति स्यात्। अपेक्षितस्य अस्मकाभिः इत्यस्यापेक्षया अस्माभकिः इति स्यात्। इमानि तु अनिष्टानि। तर्हि एषा अनिष्टता कदा जायमाना वर्तते? यदा अव्ययसर्वनाम्नाम् अकच प्राक्टेः इत्यत्र सुबन्तस्य अनुवर्तनं भवति तदा। सुबन्तानां सर्वनाम्नां टेः प्राक् अकच इति यदि कथयामः तदा। समीचीनम्। एषा समस्या वर्तते। समस्या आदौ सम्यक्तया अवगन्तव्या। समस्यायाः अवगमे सति परिहारस्यापि स्पष्टता स्वतः एव स्यात्। सम्यक् अग्रे कथयति, यदि तु सुपः इत्यननुवर्त्य, नाम सुपः इत्यस्य अनुवृत्तिम् अत्र अकृत्वा प्रातिपदिकात् इत्येवानुवर्त्य, एवं खलु, ज्ञाप्रातिपदिकात् इत्यस्मात् प्रातिपदिकात् इत्यस्य एव अनुवर्तनं स्वीकृत्य प्रातिपदिकादेव सर्वनाम्नां टेः प्राक् अकच् इत्यर्थः स्यात्। नाम अव्ययसर्वनाम्नाम् अकच् प्राक् टेः इत्यस्य अर्थः कः स्यात्? प्रातिपदिकानाम् एव नैव, तत्र प्रातिपदिकादेव सर्वनाम्नां टेः प्राक् अकच् इत्यर्थः च यदि स्यात्, कथयति, तर्हि त्वयका मयका इति न स्यात्। अपेक्षितं रूपं किं? त्वयका मयका। यदि प्रातिपदिकादेव कुर्मः, त्वयका इत्यत्र मूलशब्दः कः? युष्मत्। युष्मकद् इति स्थिते त्वयका इति रूपं स्यात्। युष्मच्छब्दस्य प्रक्रिया च पूर्वं पठिता अस्ति शब्दाधिकारे। मयका इति न स्यात्। अस्मकद् इति शब्दात् तृतीया विभक्तौ मयका इति अपेक्षितं तन्न स्यात्। परन्तु किं स्यात्? कथयति, त्वकया मकया इति स्यात् इत्यतः उभयथापि क्लेशः अस्ति। इष्टानि रूपाणि उभयथा अपि न लभ्यमानानि सन्ति। सुबन्तानां सर्वनाम्नाम् अकच् भवति इति यदि कथयामः, सुबन्तानां सर्वनाम्नां टेः प्राक् अकच् कथयामः तर्हि अपि अनिष्टानि रूपाणि भवन्ति। प्रातिपदिकस्य टेः प्राक् अकच् कथयामः सर्वनाम्नः, तर्हि अपि अनिष्टानि रूपाणि लभ्यमानानि वर्तन्त एव। एवं खलु। अतः प्रकृते कोऽसौ उपायः आश्रयणीयः येन अभीष्टं लभ्येत, इष्टानि रूपाणि सिद्धानि स्युः। यतोहि समस्या एषा जाता अस्ति, कानिचन रूपाणि तदा इष्टानि सिद्ध्यमानानि, तदा इष्टानि सेत्स्यन्ति यदा सुबन्तानां सर्वनाम्नां टेः प्रागकच् भविष्यति। कानिचन च रूपाणि तदा सिद्धानि अपेक्षितानि इष्टानि सेत्स्यन्ति यदा प्रातिपदिकानां सर्वनामशब्दानां, नाम सर्वनामशब्दस्वरूपाणि प्रातिपदिकावस्थायामेव यदा अकचन् लप्स्यन्ते वा न वा, तर्हि सुपः इत्यस्य अनुवृत्तौ अपि क्लेशः, सुपः इत्यस्य अननुवृत्तौ अपि क्लेशः। तर्हि सर्वस्मिन् अस्मिन् क्लेशे सति कश्चन उपायः आश्रयणीयः येन उभयत्रापि नियमनं स्यात्। तस्य च उपायस्य करणाय अस्माकं ऋषिः समर्थः भवति। यतः सः जानाति के शब्दाः सन्ति येषु तत्र सुबन्तानां टेः प्राक् अकच् अपेक्षितः चेत् इष्टानि लप्स्यन्ते, के शब्दाः सन्ति सर्वनामभूताः येषु प्रातिपदिकानां टेः प्राक् अकचि कृते सति अपेक्षितानि लप्स्यन्ते इति भावः।
समीचीनम् इति तत्र समस्यायां जातायां ततः परतः वार्तिकम् उच्यते किम् एतावता वस्तुतः वार्तिकस्य पठनादपि पूर्वम् एतावता यः पक्षः अथवा या अवतरणिका उपस्थापिता तस्याः महत्त्वं वर्तते यतः तद् अवगतं यदि तर्हि तस्य समाधानं तु निश्चयेन अवगतं भवति समस्या यावता नावगता भवति तावत्पर्यन्तं समाधानस्य अन्वेषणं न सर्वथा सम्भवति इति एवं खलु अतः वार्तिकमस्ति अग्रे मूले एव उक्तम् ओकारसकारभकारादौ सुपि सर्वनाम्नष्टेः प्रागकच् अन्यत्र तु सुबन्तस्य टेः प्रागकच् इति अत्रैव एतस्य वार्तिकस्य अर्थः ज्ञेयः यद्यपि पठित्वैव अर्थः स्पष्टः ज्ञायते तथापि वयं सरलतया अवगमनाय प्रयत्नं कुर्मः अवगमिष्यामः ओकारसकारभकारादौ सप्तम्यन्तमिदं पदं भवति सुपि इदमपि सप्तम्यन्तं भवति सर्वनाम्नः षष्ठ्यन्तं भवति टेः षष्ठ्यन्तं भवति प्राक् पटेः इति पञ्चम्यन्तं प्राक् इति अव्ययं भवति अकच् प्रथमान्तम् अन्यत्र अव्ययं तु अव्ययं सुबन्तस्य षष्ठ्यन्तं सुबन्ते यस्य तत् सुबन्तं तस्य सुबन्तस्य टेः पञ्चम्यन्तं प्राक् अव्ययम् अकच् इति प्रथमान्तम् समीचीनम् ओकारसकारभकारादौ कोऽर्थः नाम विग्रहः कथम् ओकारश्च सकारश्च भकारश्च ओकारसकारभकाराः ओकारसकारभकाराः आदौ सन्ति यस्य सुपः सः सुप् ओकारसकारभकारादिः भवति तस्मिन् ओकारसकारभकारादौ इति एवं खलु इतरेतरयोगद्वन्द्वगर्भबहुव्रीहि समासः अत्र प्रत्येतव्यः नैव अत्र ज्ञातव्यः समीचीनम् ततः अग्रे वार्तिकस्य अर्थः सरलः एव अस्ति व्याख्याता कथयति वार्तिकमिदम् अग्रे कथयति ओकारादौ सकारादौ भकारादौ च सुपि कः कः सुप् ओकारादिः वर्तते प्रथमाविभक्तेः द्विवचने एवं खलु औ नैव सः नास्ति सः तु ओकारादिः अस्ति ओकारेण औकारस्य ग्रहणं च न भवति कुतः यथा सावर्ण्यं नास्ति अय्यौचिति पृथक् सूत्रारम्भात् अनयोः सावर्ण्यं नास्ति सम्यक् अतः ओकारेण अत्र ओस् इति प्रत्ययः एव स्वीकर्तव्यः यः ओकारादिः अस्ति सकारादिः कः सुप्रत्ययः सुप् इति च प्रत्ययः सम्यक् भकारादिः कः भिस् भ्यां भ्यस् एते भकारादयः ओकारसकारभकारादौ कथयति व्याख्याता ओकारादौ सकारादौ भकारादौ च सुपि सर्वनाम्नष्टेः प्रागकच् नाम एतादृशः सुप् परतः यदि भवति ओकारादिः सकारादिः भकारादिः च तर्हि सर्वनाम्नः टेः प्रागेव अकच् भवति कथयति अन्यत्र तु सुबन्तस्य एव सर्वनाम्नष्टेः प्रागकच् इत्यर्थः अन्यत्र तु सुबन्तं यद् वर्तते तस्य एव टेः प्राक् अकच् तत्र भवति इति वार्तिकस्य अस्य अर्थः भवति समीचीनम् इदं तु वार्तिकम् इतः अग्रे पठिष्यामः इदं तु वार्तिकम् इति यद् वर्तते अद्यतनपाठे तावत् अत्रैव एतावानेव विशेषः अस्माभिः अत्र पठ्यते अत्रैव मङ्गलं कुर्मः एतस्य पाठस्य उपसंहरणं च कुर्मः अग्रिमे पाठे पुनः अग्रिमं विषयम् आदाय उपस्थिताः भविष्यामः मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र तद्धितेषु प्रागिवीयप्रकरणस्य अस्य 10मः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।